ಇವತ್ತಿನ ವಿಡಿಯೋವನ್ನು ಶುರು ಮಾಡ್ತೇನೆ. ಇವತ್ತು ನಾವು ಕೇಳ್ತಿರುವ ಮಹಾಮೃತ್ಯುಂಜಯ ಸ್ತೋತ್ರವನ್ನು 7 ಬಾರಿ ಭಕ್ತಿಯಿಂದ ಕೇಳಿದ್ರೆ ಇಡೀ ವರ್ಷದ ಫಲ ಒಂದೇ ದಿನದಲ್ಲಿ ಸಿಗ್ತದೆ. ಈ ಸ್ತೋತ್ರ ತ್ರಿಲೋಕದಲ್ಲೂ ಸಿಗುವುದು ಕಷ್ಟ ಅಂತ ಈ ಸ್ತೋತ್ರದಲ್ಲೇ ಹೇಳಿದ್ದಾರೆ. ಈ ಮಹಾಮೃತ್ಯುಂಜಯ ಸ್ತೋತ್ರವನ್ನು ಇವತ್ತು ಬೆಳಿಗ್ಗೆ, ಮಧ್ಯಾಹ್ನ, ಸಂಜೆ ಹಾಗೂ ರಾತ್ರಿ 7 ಬಾರಿ ಕೇಳುವುದ್ರಿಂದ ಸಿಗುವ ಬೇರೆ ಫಲಗಳು ಏನೇನಂದ್ರೆ ಪುಣ್ಯಫಲ ಪ್ರಾಪ್ತಿಯಾಗ್ತದೆ, ಎಲ್ಲ ದೇವರ ಆಶೀರ್ವಾದ ಪ್ರಾಪ್ತಿಯಾಗ್ತದೆ, ಮಹಾದೇವಿಯ ಕೃಪೆ ಸದಾ ನಮ್ಮ ಮೇಲೆ ಇರ್ತದೆ, ಶತ್ರುಬಾಧೆ ನಾಶವಾಗ್ತದೆ. ಗ್ರಹ ಅಂದ್ರೆ ಮನೆಯಲ್ಲಿ ಇವತ್ತು ರಾತ್ರಿ 12 ಗಂಟೆಯಿಂದ ಬೆಳಿಗ್ಗೆ 4:30ವರೆಗೆ ಆದರೂ ಸ್ಟ್ರೇಟ್ ಕೂತ್ಕೊಂಡು ಜಾಗರಣೆ ಮಾಡಿ. ನಿನ್ನೆ ನಾನು ಕೇಳಿದ ಪ್ರಶ್ನೆ, ದತ್ತಗುರುಗಳಿಗೆ ಎಷ್ಟು ಸಹೋದರರು ಇದ್ದಾರೆ ಅಂತ. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ಬಿ 2, ಚಂದ್ರದೇವರು ಹಾಗೂ ದೂರ್ವಾಸ ಮುನಿಗಳು. ಸರಿ ಉತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರು ಶ್ರೀದೇವಿ HS. ಶ್ರೀದೇವಿಯವರೇ, ಇವತ್ತು ಬೆಳಿಗ್ಗೆ ಹಾಗೂ ರಾತ್ರಿ ಈ ಸ್ತೋತ್ರವನ್ನು ಭಕ್ತಿಯಿಂದ ಕೇಳಿ ಅಂತ ಹೇಳ್ತಾ ಇವತ್ತಿನ ಪ್ರಶ್ನೆಯನ್ನು ನೋಡುವ. ಮಹಾಶಿವರಾತ್ರಿ ಯಾವ ತಿಥಿಯೆಂದು ಆಚರಿಸಲಾಗುತ್ತದೆ? ಎ ಏಕಾದಶಿ, ಬಿ ದ್ವಾದಶಿ, ಸಿ ತ್ರಯೋದಶಿ, ಚತುರ್ದಶಿ. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರನ್ನು ನಾಳಿನ ವಿಡಿಯೋದಲ್ಲಿ ಹೇಳ್ತೇನೆ. ಬನ್ನಿ ಈಗ ಈ ಶಕ್ತಿಶಾಲಿ ಮಹಾಮೃತ್ಯುಂಜಯ ಸ್ತೋತ್ರವನ್ನು 7 ಬಾರಿ ಭಕ್ತಿಯಿಂದ ಕೇಳುವ. ಅದಕ್ಕಿಂತ ಮುಂಚೆ ಓಂ ಮಹಾಮೃತ್ಯುಂಜಯಾಯ ನಮಃ ಅಂತ ಕಮೆಂಟ್ ಮಾಡಿ. ಚಾನಲಿಗೆ ಹೊಸಬ್ರಾಗಿದ್ರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ, ಹತ್ರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ, ಆಲ್ ಅನ್ನೋ ಆಪ್ಷನ್ ಅನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ. ಓಂ ನಮೋ ಭಗವತೆ ಮೃತ್ಯುಂಜಯಾಯ. ಭೈರವ ಉವಾಚ. ಶೃಣುಷ್ವ ಪರಮೇಶಾನಿ ಕವಚಂ ಮನ್ಮುಬೋಧಿತಂ ಮಹಾಮೃತ್ಯುಂಜಯಸ್ಯಾಸ್ಯ ನದೇಯಂ ಪರಮಾದ್ಭುತಂ ಯಂ ಧೃತ್ವಾ ಯಂ ಪಠಿತ್ವಾ ಚ ಯಂ ಶ್ರುತ್ವಾ ಕವಚೋತ್ತಮಂ ತ್ರೈಲೋಕ್ಯಾಧಿಪತಿರ್ಭೂತ್ವಾ ಸುಖಿತೋಸ್ಮಿ ಮಹೇಶ್ವರಿ ತದೇವ ವರ್ಣಯಿಷ್ಯಾಮಿ ತವ ಪ್ರೀತ್ಯಾ ವರಾನನೆ ತಥಾಪಿ ಪರಮಂ ತತ್ತ್ವಂ ಸದಾತವ್ಯಂ ದುರಾತ್ಮನೆ. ಓಂ ಅಸ್ಯ ಶ್ರೀ ಮಹಾಮೃತ್ಯುಂಜಯ ಕವಚಸ್ಯ ಶ್ರೀ ಭೈರವ ಋಷಿಃ ಗಾಯತ್ರೀ ಛಂದಃ ಶ್ರೀ ಮೃತ್ಯುಂಜಯ ರುದ್ರೋ ದೇವತಾ. ಓಂ ಬೀಜಂ ಜಂ ಶಕ್ತಿಃ ಸಹ ಕೀಲಕಂ ಹೌ ಇತಿ ತತ್ತ್ವಂ ಚತುರ್ವರ್ಗಫಲಸಾಧನೆ ವಿನಿಯೋಗಃ. ಓಂ ಚಂದ್ರಮಂಡಲಮಧ್ಯಸ್ಥೆ ರುದ್ರಮಾತೆ ವಿಚಿತ್ರತೆ ತತ್ರಸ್ಥಂ ಚಿಂತಯೇತ್ ಸಾಧ್ಯಂ ಮೃತ್ಯುಂ ಪ್ರಾಪ್ತೋಪಿ ಜೀವತಿ. ಓಂ ಜೂಂ ಸಹ ಹೌಂ ಶಿರಃ ಪಾತು ದೇವೋ ಮೃತ್ಯುಂಜಯೋ ಮಮ ಶ್ರೀ ಶಿವೋ ವೈ ಲಲಾಟಂ ಚ. ಓಂ ಹೌಂ ಭ್ರುವೌ ಸದಾಶಿವಃ ನೀಲಕಂಠೋವತಾನ್ನೇತ್ರೇ ಕಪರ್ದೀಮೇವತಾಶ್ರುತಿ ತ್ರಿಲೋಚನೋವದಾದ್ಗಂಡೌ ನಾಸಾಂ ಮೇ ತ್ರಿಪುರಾಂತಕಃ ಮುಖಂ ಪೀಯೂಷಘಟಭ್ರಾ ದೋಷ್ಟೌ ಮೇ ಕೃತ್ತಿಕಾಂಬರಃ ಹನುಂ ಮೇ ಹಾಟಕೇಶಾನೋ ಮುಖಂ ವಟುಕಭೈರವಃ ಕಂತರಾಂ ಕಾಲಮಥನೋ ಗಲಂ ಗಣಪ್ರಿಯೋವತು ಸ್ಕಂದೌ ಸ್ಕಂದಪಿತಾ ಪಾತು ಹಸ್ತಾ ಮೇ ಗಿರಿಶೋವತು ನಖಾನ್ ಮೇ ಗಿರಿಜಾನಾಥಃ ಪಾಯಾದಂಗುಳಿಸಂಯುತಾನ್ ಸ್ತನೌ ತಾರಾಪತಿಃ ಪಾತು ವಕ್ಷಃ ಪಶುಪತಿರ್ಮಮ ಕುಕ್ಷಿಂ ಕುಬೇರವದನಃ ಪಾರ್ಶ್ವೌ ಮೇ ಮಾರಶಾಸನಃ ಶರ್ವಃ ಪಾತು ತಥಾ ನಾಭಿಂ ಶೂಲೀ ಪೃಷ್ಠಂ ಮಮಾವತು ಶಿಷ್ಣಂ ಮೇ ಶಂಕರಃ ಪಾತು ಗುಹ್ಯಂ ಗುಹ್ಯಕವಲ್ಲಭಃ ಕಟಿಂ ಕಾಲಾಂತಕಃ ಪಾಯಾದೂರೋ ಮೇಂದಕಘಾತಕಃ ಜಾಗರೂಕೋವತಾ ಜಾನು ಜಂಘೇ ಮೇ ಕಾಲಭೈರವಃ ಗುಲ್ಫೋಪಾಯಾಜ್ಜಟಾಧಾರಿ ಪಾದೌ ಮೃತ್ಯುಂಜಯೋವತು ಪಾದಾದಿಮೂರ್ಧಪರ್ಯಂತಂ ಸದ್ಯೋ ಜಾತೋ ಮಮಾವತು. रक्षाहीनं नामहीनं वपुः पात्वमृतेश्वरः। पूर्वे बलविकरणो दक्षिणे कालशासनः। पश्चिमे पार्वतीनाथः उत्तरे मां मनोन्मनः। ऐशान्यामीश्वरः पायादाग्नेयामग्निलोचनः। नैऋत्यां शम्भुरव्यान्मां वायव्यां वायुवाहनः। ऊर्ध्वं बलप्रमथनः पाताळे परमेश्वरः। दशदिक्षु सदा पातु महामृत्युञ्जयश्च मां। रणे राजकुले द्यूते विषमे प्राणसंशये। पायादों जुं महारुद्रः देवदेवो दशाक्षरः। प्रभाते पातु मां ब्रह्मा मध्याह्ने भैरवोऽवतु। सायं सर्वेश्वरः पातु निशायां नित्यचेतनः। अर्धरात्रे महादेवो निशान्ते मां महोदयः। सर्वदा सर्वतः पातु ॐ जूं सः हौं मृत्युञ्जयः। इतीदं कवचं पुण्यं त्रिषु लोकेषु दुर्लभं। सर्वमन्त्रमयं गुह्यं सर्वयन्त्रेषु गोपितं। पुण्यं पुण्यप्रदं दिव्यं देवदेवादिदैवतं। य इदं च पठेन्मन्त्रं कवचं वाचयेत्ततः। तस्य हस्ते महादेवी त्र्यम्बकस्याष्टसिद्धयः। रणे धृत्वा चरेद्युद्धं हत्वा शत्रुजयं लभेत्। जपं कृत्वा गृहे देवी सम्प्राप्स्यसि सुखं पुनः। महाभये महारोगे महामारी भये तथा। ॐ नमो भगवते मृत्युञ्जयाय। भैरव उवाच। शृणुष्व परमेशानि कवचं मन्मुबोधितं। महामृत्युञ्जयस्यास्य न देयं परमाद्भुतं। यं धृत्वा यं पठित्वा च यं श्रुत्वा कवचोत्तमं। त्रैलोक्याधिपतिर्भूत्वा सुखितोऽस्मि महेश्वरी। तदेव वर्णयिष्यामि तव प्रीत्या वरानने। तथापि परमं तत्त्वं सदातव्यं दुरात्मने। ॐ अस्य श्रीमहामृत्युञ्जयकवचस्य श्रीभैरवऋषिः गायत्री छन्दः श्रीमृत्युञ्जयरुद्रो देवता। ॐ बीजं जं शक्तिः सह कीलकं हौ इति तत्त्वं। चतुर्वर्गफलसाधने विनियोगः। ॐ चन्द्रमण्डलमध्यस्थे रुद्रमाते विचित्रते। तत्रस्थं चिन्तयेत् साध्यं मृत्युं प्राप्तोऽपि जीवति। ॐ जूं सः हौं शिरः पातु देवो मृत्युञ्जयो मम। श्रीशिवो वैललाटं च। ॐ हौं भ्रुवौ सदाशिवः। नीलकण्ठोऽवतान्नेत्रे कपर्दीमेवताश्रुति। त्रिलोचनो वदाद्गण्डौ नासां मे त्रिपुरान्तकः। मुखं पीयूषघटभ्रा दोष्टौ मे कृत्तिकाम्बरः। हनुं मे हाटकेशानो मुखं वटुकभैरवः। कन्तरां कालमथनो गलं गणप्रियोऽवतु। स्कन्दौ स्कन्दपिता पातु हस्ता मे गिरिशोऽवतु। नखान् मे गिरिजानाथः पायादङ्गुलिसंयुतान्। स्तनौ तारापतिः पातु वक्षः पशुपतिर्मम। कुक्षिं कुबेरवदनः पार्श्वौ मे मारशासनः। शर्वः पातु तथा नाभिं शूलीपृष्ठं ममावतु। शिश्नं मे शङ्करः पातु गुह्यं गुह्यकवल्लभः। कटिं कालान्तकः पायादूरो मेन्दकघातकः। जागरूकोऽवताज्जानु जङ्घे मे कालभैरवः। गुल्फोपायाज्जटाधारी पादौ मृत्युञ्जयोऽवतु। पादादिमूर्धपर्यन्तं सद्यो जातो ममावतु। रक्षाहीनं नामहीनं वपुः पात्वमृतेश्वरः। पूर्वे बलविकरणो दक्षिणे कालशासनः। पश्चिमे पार्वतीनाथः उत्तरे मां मनोन्मनः। ऐशान्यामीश्वरः पायादाग्नेयामग्निलोचनः। नैऋत्यां शम्भुरव्यान्मां वायव्यां वायुवाहनः। ऊर्ध्वं बलप्रमथनः पाताळे परमेश्वरः। दशदिक्षु सदा पातु महामृत्युञ्जयश्च मां। रणे राजकुले द्यूते विषमे प्राणसंशये। पायादों जुं महारुद्रः देवदेवो दशाक्षरः। प्रभाते पातु मां ब्रह्मा मध्याह्ने भैरवोऽवतु। सायं सर्वेश्वरः पातु निशायां नित्यचेतनः। अर्धरात्रे महादेवो निशान्ते मां महोदयः। सर्वदा सर्वतः पातु ॐ जूं सः हौं मृत्युञ्जयः। इतीदं कवचं पुण्यं त्रिषु लोकेषु दुर्लभं। सर्वमन्त्रमयं गुह्यं सर्वयन्त्रेषु गोपितं। पुण्यं पुण्यप्रदं दिव्यं देवदेवादिदैवतं। य इदं च पठेन्मन्त्रं कवचं वाचयेत्ततः। तस्य हस्ते महादेवी त्र्यम्बकस्याष्टसिद्धयः। रणे धृत्वा चरेद्युद्धं हत्वा शत्रुजयं लभेत्। जपं कृत्वा गृहे देवी सम्प्राप्स्यसि सुखं पुनः। महाभये महारोगे महामारी भये तथा। ॐ नमो भगवते मृत्युञ्जयाय। भैरव उवाच। शृणुष्व परमेशानि कवचं मन्मुबोधितं। महामृत्युञ्जयस्यास्य न देयं परमाद्भुतं। यं धृत्वा यं पठित्वा च यं श्रुत्वा कवचोत्तमं। त्रैलोक्याधिपतिर्भूत्वा सुखितोऽस्मि महेश्वरी। तदेव वर्णयिष्यामि तव प्रीत्या वरानने। तथापि परमं तत्त्वं सदातव्यं दुरात्मने। ॐ अस्य श्रीमहामृत्युञ्जयकवचस्य श्रीभैरवऋषिः गायत्री छन्दः श्रीमृत्युञ्जयरुद्रो देवता। ॐ बीजं जं शक्तिः सह कीलकं हौ इति तत्त्वं। चतुर्वर्गफलसाधने विनियोगः। ॐ चन्द्रमण्डलमध्यस्थे रुद्रमाते विचित्रते। तत्रस्थं चिन्तयेत् साध्यं मृत्युं प्राप्तोऽपि जीवति। ॐ जूं सः हौं शिरः पातु देवो मृत्युञ्जयो मम। श्रीशिवो वैललाटं च। ॐ हौं भ्रुवौ सदाशिवः। नीलकण्ठोऽवतान्नेत्रे कपर्दीमेवताश्रुति। त्रिलोचनो वदाद्गण्डौ नासां मे त्रिपुरान्तकः। मुखं पीयूषघटभ्रा दोष्टौ मे कृत्तिकाम्बरः। हनुं मे हाटकेशानो मुखं वटुकभैरवः। कन्तरां कालमथनो गलं गणप्रियोऽवतु। स्कन्दौ स्कन्दपिता पातु हस्ता मे गिरिशोऽवतु। नखान् मे गिरिजानाथः पायादङ्गुलिसंयुतान्। स्तनौ तारापतिः पातु वक्षः पशुपतिर्मम कुक्षिं कुबेरवदनः पार्श्वौ मे मारशासनः शर्वः पातु तथा नाभिं शूलीपृष्ठं ममावतु शिश्नं मे शङ्करः पातु गुह्यं गुह्यकवल्लभः कटिं कालान्तकः पायादूरो मेन्दकघातकः जागरूकोऽवता जानु जङ्घे मे कालभैरवः गुल्फो पायाज्जटाधारी पादौ मृत्युञ्जयोऽवतु पादादिमूर्धपर्यन्तं सद्यो जातो ममावतु रक्षाहीनं नामहीनं वपुः पात्वमृतेश्वरः पूर्वे बलविकरणो दक्षिणे कालशासनः पश्चिमे पार्वतीनाथः उत्तरे मां मनोन्मनः ऐशान्यामीश्वरः पायादाग्नेयामग्निलोचनः नैऋत्यां शम्भुरव्यान्मां वायव्यां वायुवाहनः ऊर्ध्वं बलप्रमथनः पाताळे परमेश्वरः दशदिक्षु सदा पातु महामृत्युञ्जयश्च मां रणे राजकुले द्यूते विषमे प्राणसंशये पायादों जुं महारुद्रः देवदेवो दशाक्षरः प्रभाते पातु मां ब्रह्मा मध्याह्ने भैरवोऽवतु सायं सर्वेश्वरः पातु निशायां नित्यचेतनः अर्धरात्रे महादेवो निशान्ते मां महोदयः सर्वदा सर्वतः पातु ॐ जूं सः हौं मृत्युञ्जयः। इतीदं कवचं पुण्यं त्रिषु लोकेषु दुर्लभं सर्वमन्त्रमयं गुह्यं सर्वयन्त्रेषु गोपितं पुण्यं पुण्यप्रदं दिव्यं देवदेवादिदैवतं य इदं च पठेन्मन्त्रं कवचं वाचयेत्ततः तस्य हस्ते महादेवी त्र्यम्बकस्याष्टसिद्धयः रणे धृत्वा चरेद्युद्धं हत्वा शत्रुजयं लभेत् जपं कृत्वा गृहे देवी सम्प्राप्स्यसि सुखं पुनः महाभये महारोगे महामारी भये तथा। ॐ नमो भगवते मृत्युञ्जयाय। भैरव उवाच शृणुष्व परमेशानि कवचं मन्मुबोधितं महामृत्युञ्जयस्यास्य न देयं परमाद्भुतं यं धृत्वा यं पठित्वा च यं श्रुत्वा कवचोत्तमं त्रैलोक्याधिपतिर्भूत्वा सुखितोऽस्मि महेश्वरी तदेव वर्णयिष्यामि तव प्रीत्या वरानने तथापि परमं तत्त्वं सदातव्यं दुरात्मने। ॐ अस्य श्रीमहामृत्युञ्जयकवचस्य श्रीभैरवऋषिः गायत्री छन्दः श्रीमृत्युञ्जयरुद्रो देवता। ॐ बीजं जं शक्तिः सह कीलकं हौ इति तत्त्वं चतुर्वर्गफलसाधने विनियोगः। ॐ चन्द्रमण्डलमध्यस्थे रुद्रमाते विचित्रते तत्रस्थं चिन्तयेत् साध्यं मृत्युं प्राप्तोऽपि जीवति। ॐ जूं सः हौं शिरः पातु देवो मृत्युञ्जयो मम श्रीशिवो वैललाटं च। ॐ हौं भ्रुवौ सदाशिवः नीलकण्ठोऽवतान्नेत्रे कपर्दीमेवताश्रुति त्रिलोचनोऽवदाद्गण्डौ नासां मे त्रिपुरान्तकः मुखं पीयूषघटभ्रा दोष्टौ मे कृत्तिकाम्बरः हनुं मे हाटकेशानो मुखं वटुकभैरवः। कन्तरां कालमथनो गलं गणप्रियोऽवतु। स्कन्दौ स्कन्दपिता पातु हस्ता मे गिरिशोऽवतु। नखान् मे गिरिजानाथः पायादङ्गुलिसंयुतान्। स्तनौ तारापतिः पातु वक्षः पशुपतिर्मम। कुक्षिं कुबेरवदनः पार्श्वौ मे मारशासनः। शर्वः पातु तथा नाभिं शूलीपृष्ठं ममावतु। शिश्नं मे शङ्करः पातु गुह्यं गुह्यकवल्लभः। कटिं कालान्तकः पायादूरो मेन्दकघातकः। जागरूकोऽवता जानु जङ्घे मे कालभैरवः। गुल्फो पायाज्जटाधारी पादौ मृत्युञ्जयोऽवतु। पादादिमूर्धपर्यन्तं सद्यो जातो ममावतु। रक्षाहीनं नामहीनं वपुः पात्वमृतेश्वरः। पूर्वे बलविकरणो दक्षिणे कालशासनः। पश्चिमे पार्वतीनाथः उत्तरे मां मनोन्मनः। ऐशान्यामीश्वरः पायादाग्नेयामग्निलोचनः। नैऋत्यां शम्भुरव्यान्मां वायव्यां वायुवाहनः। ऊर्ध्वं बलप्रमथनः पाताळे परमेश्वरः। दशदिक्षु सदा पातु महामृत्युञ्जयश्च मां। रणे राजकुले द्यूते विषमे प्राणसंशये। पायादों जुं महारुद्रः देवदेवो दशाक्षरः। प्रभाते पातु मां ब्रह्मा मध्याह्ने भैरवोऽवतु। सायं सर्वेश्वरः पातु निशायां नित्यचेतनः। अर्धरात्रे महादेवो निशान्ते मां महोदयः। सर्वदा सर्वतः पातु ॐ जूं सः हौं मृत्युञ्जयः। इतीदं कवचं पुण्यं त्रिषु लोकेषु दुर्लभं। सर्वमन्त्रमयं गुह्यं सर्वयन्त्रेषु गोपितं। पुण्यं पुण्यप्रदं दिव्यं देवदेवादिदैवतं। य इदं च पठेन्मन्त्रं कवचं वाचयेत्ततः। तस्य हस्ते महादेवी त्र्यम्बकस्याष्टसिद्धयः। रणे धृत्वा चरेद्युद्धं हत्वा शत्रुजयं लभेत्। जपं कृत्वा गृहे देवी सम्प्राप्स्यसि सुखं पुनः। महाभये महारोगे महामारी भये तथा। ॐ नमो भगवते मृत्युञ्जयाय। भैरव उवाच। शृणुष्व परमेशानि कवचं मन्मुबोधितं। महामृत्युञ्जयस्यास्य न देयं परमाद्भुतं। यं धृत्वा यं पठित्वा च यं श्रुत्वा कवचोत्तमं। त्रैलोक्याधिपतिर्भूत्वा सुखितोऽस्मि महेश्वरी। तदेव वर्णयिष्यामि तव प्रीत्या वरानने। तथापि परमं तत्त्वं सदातव्यं दुरात्मने। ॐ अस्य श्रीमहामृत्युञ्जयकवचस्य श्रीभैरवऋषिः गायत्री छन्दः श्रीमृत्युञ्जयरुद्रो देवता। ॐ बीजं जं शक्तिः सह कीलकं हौ इति तत्त्वं। चतुर्वर्गफलसाधने विनियोगः। ॐ चन्द्रमण्डलमध्यस्थे रुद्रमाते विचित्रते। तत्रस्थं चिन्तयेत् साध्यं मृत्युं प्राप्तोऽपि जीवति। ॐ जूं सः हौं शिरः पातु देवो मृत्युञ्जयो मम। श्रीशिवो वै ललाटं च। ॐ हौं भ्रुवौ सदाशिवः। नीलकण्ठोऽवतान्नेत्रे। कपर्दीमेव ताच्छ्रुति। त्रिलोचनो वदाद्गण्डौ नासां मे त्रिपुरान्तकः। मुखं पीयूषघटभ्रा दोष्टौ मे कृत्तिकाम्बरः। हनुं मे हाटकेशानो मुखं वटुकभैरवः। कन्तरां कालमथनो गलं गणप्रियोऽवतु। स्कन्दौ स्कन्दपिता पातु हस्ता मे गिरिशोऽवतु। नखान् मे गिरिजानाथः पायादङ्गुलिसंयुतान्। स्तनौ तारापतिः पातु वक्षः पशुपतिर्मम। कुक्षिं कुबेरवदनः पार्श्वौ मे मारशासनः। शर्वः पातु तथा नाभिं शूलीपृष्ठं ममावतु। शिश्नं मे शङ्करः पातु गुह्यं गुह्यकवल्लभः। कटिं कालान्तकः पायादूरो मेन्दकघातकः। जागरूकोऽवताज्जानु जङ्घे मे कालभैरवः। गुल्फो पायाज्जटाधारी पादौ मृत्युञ्जयोऽवतु। पादादिमूर्धपर्यन्तं सद्यो जातो ममावतु। रक्षाहीनं नामहीनं वपुः पात्वमृतेश्वरः। पूर्वे बलविकरणो दक्षिणे कालशासनः। पश्चिमे पार्वतीनाथः उत्तरे मां मनोन्मनः। ऐशान्यामीश्वरः पायादाग्नेयामग्निलोचनः। नैऋत्यां शम्भुरव्यान्मां वायव्यां वायुवाहनः। ऊर्ध्वं बलप्रमथनः पाताळे परमेश्वरः। दशदिक्षु सदा पातु महामृत्युञ्जयश्च मां। रणे राजकुले द्यूते विषमे प्राणसंशये। पायादों जुं महारुद्रः देवदेवो दशाक्षरः। प्रभाते पातु मां ब्रह्मा मध्याह्ने भैरवोऽवतु। सायं सर्वेश्वरः पातु निशायां नित्यचेतनः। अर्धरात्रे महादेवो निशान्ते मां महोदयः। सर्वदा सर्वतः पातु ॐ जूं सः हौं मृत्युञ्जयः। इतीदं कवचं पुण्यं त्रिषु लोकेषु दुर्लभं। सर्वमन्त्रमयं गुह्यं सर्वयन्त्रेषु गोपितं। पुण्यं पुण्यप्रदं दिव्यं देवदेवादिदैवतं। य इदं च पठेन्मन्त्रं कवचं वाचयेत्ततः। तस्य हस्ते महादेवी त्र्यम्बकस्याष्टसिद्धयः। रणे धृत्वा चरेद्युद्धं हत्वा शत्रुजयं लभेत्। जपं कृत्वा गृहे देवी सम्प्राप्स्यसि सुखं पुनः। महाभये महारोगे महामारी भये तथा। ॐ नमो भगवते मृत्युञ्जयाय। भैरव उवाच। शृणुष्व परमेशानि कवचं मन्मुबोधितं। महामृत्युञ्जयस्यास्य न देयं परमाद्भुतं। यं धृत्वा यं पठित्वा च यं श्रुत्वा कवचोत्तमं। त्रैलोक्याधिपतिर्भूत्वा सुखितोऽस्मि महेश्वरी। तदेव वर्णयिष्यामि तव प्रीत्या वरानने। तथापि परमं तत्त्वं सदातव्यं दुरात्मने। ॐ अस्य श्रीमहामृत्युञ्जयकवचस्य श्रीभैरवऋषिः गायत्री छन्दः श्रीमृत्युञ्जयरुद्रो देवता। ॐ बीजं जं शक्तिः सह कीलकं हौ इति तत्त्वं। चतुर्वर्गफलसाधने विनियोगः। ॐ चन्द्रमण्डलमध्यस्थे रुद्रमाते विचित्रते। तत्रस्थं चिन्तयेत् साध्यं मृत्युं प्राप्तोऽपि जीवति। ॐ जूं सः हौं शिरः पातु देवो मृत्युञ्जयो मम। श्रीशिवो वैललाटं च। ॐ हौं भ्रुवौ सदाशिवः। नीलकण्ठोऽवतान्नेत्रे कपर्दीमेवताच्छ्रुति। त्रिलोचनो वदाद्गण्डौ नासां मे त्रिपुरान्तकः। मुखं पीयूषघटभ्रा दोष्टौ मे कृत्तिकाम्बरः। हनुं मे हाटकेशानो मुखं वटुकभैरवः। कन्तरां कालमथनो गलं गणप्रियोऽवतु। स्कन्दौ स्कन्दपिता पातु हस्ता मे गिरिशोऽवतु। नखान् मे गिरिजानाथः पायादङ्गुलिसंयुतान्। स्तनौ तारापतिः पातु वक्षः पशुपतिर्मम। कुक्षिं कुबेरवदनः पार्श्वौ मे मारशासनः। शर्वः पातु तथा नाभिं शूलीपृष्ठं ममावतु। शिश्नं मे शङ्करः पातु गुह्यं गुह्यकवल्लभः। कटिं कालान्तकः पायादूरो मेन्दकघातकः। जागरूकोऽवता जानु जङ्घे मे कालभैरवः। गुल्फो पायाज्जटाधारी पादौ मृत्युञ्जयोऽवतु। पादादिमूर्धपर्यन्तं सद्यो जातो ममावतु। रक्षाहीनं नामहीनं वपुः पात्वमृतेश्वरः। पूर्वे बलविकरणो दक्षिणे कालशासनः। पश्चिमे पार्वतीनाथः उत्तरे मां मनोन्मनः। ऐशान्यामीश्वरः पायादाग्नेयामग्निलोचनः। नैऋत्यां शम्भुरव्यान्मां वायव्यां वायुवाहनः। ऊर्ध्वं बलप्रमथनः पाताळे परमेश्वरः। दशदिक्षु सदा पातु महामृत्युञ्जयश्च मां। रणे राजकुले द्यूते विषमे प्राणसंशये। पायादों जुं महारुद्रः देवदेवो दशाक्षरः। प्रभाते पातु मां ब्रह्मा मध्याह्ने भैरवोऽवतु। सायं सर्वेश्वरः पातु निशायां नित्यचेतनः। अर्धरात्रे महादेवो निशान्ते मां महोदयः। सर्वदा सर्वतः पातु ॐ जूं सः हौं मृत्युञ्जयः। इतीदं कवचं पुण्यं त्रिषु लोकेषु दुर्लभं। सर्वमन्त्रमयं गुह्यं सर्वयन्त्रेषु गोपितं। पुण्यं पुण्यप्रदं दिव्यं देवदेवादिदैवतं। य इदं च पठेन्मन्त्रं कवचं वाचयेत्ततः। तस्य हस्ते महादेवी त्र्यम्बकस्याष्टसिद्धयः। रणे धृत्वा चरेद्युद्धं हत्वा शत्रुजयं लभेत्। जपं कृत्वा गृहे देवी सम्प्राप्स्यसि सुखं पुनः। महाभये महारोगे महामारी भये तथा। ॐ नमो भगवते मृत्युञ्जयाय। भैरव उवाच। शृणुष्व परमेशानि कवचं मन्मुबोधितं। महामृत्युञ्जयस्यास्य न देयं परमाद्भुतं। यं धृत्वा यं पठित्वा च यं श्रुत्वा कवचोत्तमं। त्रैलोक्याधिपतिर्भूत्वा सुखितोऽस्मि महेश्वरी। तदेव वर्णयिष्यामि तव प्रीत्या वरानने। तथापि परमं तत्त्वं सदातव्यं दुरात्मने। ॐ अस्य श्रीमहामृत्युञ्जयकवचस्य श्रीभैरवऋषिः, गायत्री छन्दः, श्रीमृत्युञ्जयरुद्रो देवता। ॐ बीजं जं शक्तिः सह कीलकं हौ इति तत्त्वं। चतुर्वर्गफलसाधने विनियोगः। ॐ चन्द्रमण्डलमध्यस्थे रुद्रमाते विचित्रते तत्रस्थं चिन्तयेत् साध्यं मृत्युं प्राप्तोऽपि जीवति। ॐ जूं सः हौं शिरः पातु देवो मृत्युञ्जयो मम। श्रीशिवो वैललाटं च। ॐ हौं भ्रुवौ सदाशिवः। नीलकण्ठोऽवतान्नेत्रे कपर्दीमेवताच्छ्रुति। त्रिलोचनो वदाद्गण्डौ नासां मे त्रिपुरान्तकः। मुखं पीयूषघटभ्रा दोष्टौ मे कृत्तिकाम्बरः। हनुं मे हाटकेशानो मुखं वटुकभैरवः। कन्तरां कालमथनो गलं गणप्रियोऽवतु। स्कन्दौ स्कन्दपिता पातु हस्ता मे गिरिशोऽवतु। नखान् मे गिरिजानाथः पायादङ्गुलिसंयुतान्। स्तनौ तारापतिः पातु वक्षः पशुपतिर्मम। कुक्षिं कुबेरवदनः पार्श्वौ मे मारशासनः। शर्वः पातु तथा नाभिं शूलीपृष्ठं ममावतु। शिश्नं मे शङ्करः पातु गुह्यं गुह्यकवल्लभः। कटिं कालान्तकः पायादूरो मेन्दकघातकः। जागरूकोऽवताज्जानु जङ्घे मे कालभैरवः। गुल्फोपायाज्जटाधारी पादौ मृत्युञ्जयोऽवतु। पादादिमूर्धपर्यन्तं सद्यो जातो ममावतु। रक्षाहीनं नामहीनं वपुः पात्वमृतेश्वरः। पूर्वे बलविकरणो दक्षिणे कालशासनः। पश्चिमे पार्वतीनाथः उत्तरे मां मनोन्मनः। ऐशान्यामीश्वरः पायादाग्नेयामग्निलोचनः। नैऋत्यां शम्भुरव्यान्मां वायव्यां वायुवाहनः। ऊर्ध्वं बलप्रमथनः पाताळे परमेश्वरः। दशदिक्षु सदा पातु महामृत्युञ्जयश्च मां। रणे राजकुले द्यूते विषमे प्राणसंशये। पायादों जुं महारुद्रः देवदेवो दशाक्षरः। प्रभाते पातु मां ब्रह्मा मध्याह्ने भैरवोऽवतु। सायं सर्वेश्वरः पातु निशायां नित्यचेतनः। अर्धरात्रे महादेवो निशान्ते मां महोदयः। सर्वदा सर्वतः पातु ॐ जूं सः हौं मृत्युञ्जयः। इतीदं कवचं पुण्यं त्रिषु लोकेषु दुर्लभं। सर्वमन्त्रमयं गुह्यं सर्वयन्त्रेषु गोपितं। पुण्यं पुण्यप्रदं दिव्यं देवदेवादिदैवतं। य इदं च पठेन्मन्त्रं कवचं वाचयेत्ततः। तस्य हस्ते महादेवी त्र्यम्बकस्याष्टसिद्धयः। रणे धृत्वा चरेद्युद्धं हत्वा शत्रुजयं लभेत्। जपं कृत्वा गृहे देवी सम्प्राप्स्यसि सुखं पुनः। महाभये महारोगे महामारी भये तथा। ಧನ್ಯವಾದಗಳು.